श्रीगुरुभ्यो नमः। हरि ओम्। अथ पुरुषसूक्तं प्रारम्भः। ॐ तत्संजोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्त्वद्विपदे शञ्चतुष्पदे। ओम शांति शांति शांति। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विस्ततो भृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदकं सर्वं यद्भूतं यच्चभव्यम् उतावृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा। अतो ज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यावृतं दिवि त्रिपादोऽर्थ उदैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वव्यक्रामतु शासनादशने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञवतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्भस्तरद्धविः सप्तास्यासं परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् जिज्ञात् सर्वहुतः सम्भृतं बृहदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् जिज्ञात् सर्वहुतः अतिस्सामानि जिज्ञिरे छन्दागुंसि जिज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कतिधाव्यकल्पयन् मुखं किमस्य कौ बाहू का भूरूपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरू तदस्य तद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वाजुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्याम्भो मृत्युशस्त्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वानमृतयः भवति नान्यः पन्था अजराय विद्यते यज्ञेन यज्ञमहितं तदेवाः तानि धर्माणि पृथवान्यासम् ते हनाकं महिमानश्च दन्ते यत्र पूर्वे साध्यास्तन्ति देवाः अभ्यस्तम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असनुवसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम्
इष्टं मनुषाण अमुं मनुषाण सर्वं मनुषाण तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शङ्खचतुष्पदे ॐ शान्तिः शान्तिः शान्तिः।